मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। किं सूत्रं वर्तते इदानीं? किं सूत्रं पाठनीयम्? यें ह्रस्वात् सम्बुद्धेः इति खलु? यें ह्रस्वात् सम्बुद्धेः इति। एवं यें ह्रस्वात् सम्बुद्धेः इति सूत्रम् अभवदिति मन्ये। अनन्तरं यें ह्रस्वात् सम्बुद्धेः तदेव सूत्रं पाठनीयम्। यें ह्रस्वात् सम्बुद्धेः अत्र इदं विधिसूत्रम् इति कथ्यते। अनेन सम्बुद्धेः हलः लोपः विधीयते। यें ह्रस्वात् सम्बुद्धेः इति द्विपदात्मकं सूत्रं वर्तते। तथा च हल्न्याभ्यो दीर्घासुतस्य प्रक्तं हल् इत्यतः हल् इत्यत् अनुवर्तते, प्रथमान्तम् अनुवर्तते। अनन्तरं तत् हल् इति इत्यत्र अन्वयं प्राप्नोति। अङ्गात् परं हल् लुप्यते। लोपो व्योर्वलि इति सूत्रेण लोपः इत्यनुवर्तते। स च अत्र लोपः इति कर्मणि घञ् प्रत्ययः आगतः वर्तते। लोपः इति, नो चेत् हलः लोपः इति व्याख्यानं कर्तव्यम्। अत्र हल् लुप्यते इति हल् लोपः इति व्याख्यानं कृतं वर्तते। अतः अत्र कर्मणि घञ्, नो चेत् हल् इति न भवति। हलः इति षष्ठी स्यात्, तत्र षष्ठी नास्ति, हल् इत्यस्ति प्रथमान्तम्। अतः अत्र घञ् प्रत्ययः आगतः कर्मणि इति ज्ञातव्यं भवति। तथा च अत्र सम्बुद्धेः इति अवयवषष्ठी वर्तते। तथा एवञ्च सूत्रार्थः एवं भवति। इदानीं सम्बुद्धेः अवयवभूतः हल् इति, अर्थात् येङन्तात् ह्रस्वान्तात् च अङ्गात् परं यत् सम्बुद्धेः अवयवभूतं हल् तत् लुप्यते इति। एवं सूत्रार्थः भवति। अङ्गात् परम् अङ्गात् हल् लुप्यते सम्बुद्धेः अवयवभूतः चेत् इति। सम्बुद्धेश्चेत् इत्यस्य सम्बुद्धेः अवयवभूतः वर्णः हल् इत्यर्थः। अत्र एवम् इदानीं प्रकृते पश्यामः। हे राम सु इत्यस्ति। हे राम सु इत्यत्र उकारः गच्छति अनुबन्धलोपेन। उकारस्य गमनानन्तरं तत्र किं भवति? हे राम स इत्यस्ति। स इत्यस्य यें ह्रस्वात् सम्बुद्धेः इति सूत्रेण येङन्तात् ह्रस्वान्तात् अङ्गात् इति, अङ्गात् इत्युक्ते अङ्गात् परे विद्यमान हल् वर्णस्य लोपः भवति सम्बुद्धेः अवयवः चेत्। स इति प्रत्ययः सम्बुद्ध्यवयवः वर्तते इति कृत्वा तस्य लोपः भवति। लोपानन्तरं हे राम इति रूपं सिद्ध्यति इत्यर्थः। एवम् इदानीम् अत्र
कश्चन विशेषः वर्तते। कः सः विशेषः इत्युक्ते यद्यपि येङ्घ्रस्वात् सम्बुद्धेः इति सूत्रे अङ्ग इति पदं नास्ति, अङ्ग इति पदं नास्ति, परन्तु कथं तत्र व्याख्याने वृत्तौ कथम् आगतं वर्तते इति चेत् तत्र अङ्गादित्याक्षिप्यते इति, सम्बुद्धिः अङ्गादित्याक्षिप्यते इति। आक्षेपः नाम अहं पूर्वमेव उक्तवान्, तत्र भवतां डिस्टर्ब् भवति, किञ्चित् तत्र म्यूट् करोतु। तत्र किं भवति, अङ्गात् इति आक्षिप्यते, सम्बुद्धिः अङ्गम् आक्षिपति। आक्षेपः नाम पूर्वमेव अहम् उक्तवान्, किमित्युक्ते तत्र उपसर्गादृतिधातौ इत्यादौ तावत् उपसर्गादित्येव अलं, धातौ इति किमर्थम्, उपसर्गात् इत्युक्ते तत्र धातुः लभ्यते एव, अर्थात् इदानीम् उदाहरणार्थं येन विना यदनुपपद्यते तत् किञ्चित् आक्षिपति, तत् उदाहरणार्थं दिवा अभुञ्जानः देवदत्तः पीनो वर्तते इत्युक्ते तत्र किं भवति, दिवा अभुञ्जानः देवदत्तः अर्थात् दिवा भोजनं न करोति परन्तु पीनः वर्तते इत्युक्ते येन विना अर्थात् भोजनं विना पीनत्वं नोपपद्यते। अतः तत् पीनत्वं किम् आक्षिपति इत्युक्ते रात्रिभोजनम् आक्षिपति, अर्थात् रात्रिभोजनवान् एषः इति आक्षिपति। तथा च अत्रापि सम्बुद्धिः इत्युक्ते सम्बुद्धिः इति संज्ञा तावत् कस्य वर्तते, सम्बुद्धिः इति संज्ञा तावत् सु इति प्रत्ययस्य, अर्थात् एकवचनं सम्बुद्धिः इति सूत्रेण तस्य सम्बुद्धिः। तथा च स च प्रत्ययः, प्रत्यये परे विद्यमाने सति पूर्वस्य अङ्ग इति संज्ञा भवति इति अग्रे वक्ष्यति। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययेऽङ्गम् इति सूत्रेण तत्र अङ्गसंज्ञा विधीयते, अङ्गसंज्ञा। तथा च एवम् अङ्गसंज्ञायां सत्याम् अर्थात् प्रत्यये परे पूर्वत्र विद्यमान शब्दः प्रकृतिः किं भवति, अङ्गसंज्ञं प्राप्नोति इति। तथा च अत्र सम्बुद्धेः येङ्घ्रस्वात् सम्बुद्धेः इत्यत्र सम्बुद्धि इति पदं तावत् किम् आक्षिपति, पूर्वत्र विद्यमानशब्दः अङ्गसंज्ञकः एव भवेत् इति आक्षिपति। तथा च आक्षेपलब्धं वर्तते अत्र अङ्गात् इति। तथा च अङ्गादिति आक्षिप्तः सः व्याख्यानम् एवं क्रियते, किमिति येङन्तात् ह्रस्वान्तात्, अङ्गात् इत्यस्य येङ् ह्रस्वात् इति विशेषणं। तथा च विशेषणत्वात् येन विधिस्तदन्तस्य इति विशेषणं तदन्तस्य संज्ञा स्यात्। तथा च किं भवति, येङन्तात् ह्रस्वान्तात् अङ्गात् हल् लुप्यते सम्बुद्धेः अवयवः चेत् इति, सम्बुद्धेः अवयवः चेत् इति। तथा च एवं सूत्रार्थः सम्पद्यते। इदानीम् अत्र अयं प्रश्नः वर्तते, भोः किमर्थम् अत्र अङ्गात् इति आक्षिप्यते, आक्षेपः मास्तु, यदि अर्थात् लब्धम् अर्थात् सम्बुद्धि आक्षिप्तम् अङ्ग इति पदम् अत्र मास्तु, केवलम् अङ्ग इति पदाभावेपि तत्र व्याख्यानं कर्तुं शक्यते। कुतः, इदानीं येङ्घ्रस्वात् सम्बुद्धेः इति सूत्रेण ह्रस्वात् परं सम्बुद्धि अवयवभूतं हल् वर्णः, सम्बुद्धि अवयवभूत हल् अक्षरं लोपः भवति इति व्याख्यानं कुर्मः चेत् का हानिः वर्तते। हे राम सु इत्यवस्थायां राम इत्यत्र मकारोत्तराकारः ह्रस्ववर्णः वर्तते, ह्रस्वात् परे विद्यमान सुप्रत्ययस्य लोपः भवति। तथा च हे राम इति रूपं सिद्ध्यत्येव। किमर्थं तत्र सम्बुद्धि आक्षिप्त अङ्ग इति पदस्य अत्र मेलनेन
तस्य अंग इति पदस्य एवं एङ् ह्रस्वादिति विशेषणं कृत्वा अनन्तरं विशेषणं तदन्तस्य संज्ञा स्यादिति एवं रीत्या व्याख्यानं किमर्थं कर्तव्यम् इति प्रश्नः। अयम् एकः प्रश्नः। अपरः प्रश्नः अपि वर्तते, द्वितीयः प्रश्नः। कः इत्युक्ते इदानीं पश्यतु, अत्र इदानीं दिवा अभुञ्जानः देवदत्तः पीनो वर्तते इति भवति चेत् वाक्यं, तदा किं करोति? येन विना यदनुपपद्यते, भोजनं विना पीनत्वम् अनुपपद्यते, तत् पीनत्वं किम् आक्षेपति? रात्रिभोजनवान् देवदत्तः इत्याक्षेपति। तथा च यदाक्षिपति अर्थात् तत्र कार्यकारणभावः वर्तते। पीनत्वम् उपपद्यते चेत् तत्र भोजनवान् एव भवेदिति। तथा च भोजनवान् देवदत्तः एव भवेत्। कुतः? कार्यकारणभावः सामानाधिकरणं तावत् आवश्यकं। तथा च पीनत्वस्य कुत्र अन्वयः भवति? यः रात्रिभोजनवान् देवदत्तः वर्तते तस्मिन्नेव अन्वयः। तथा च पीनत्वं चैत्रे, रात्रिभोजनं तावत् देवदत्ते वक्तुं शक्यते वा? न शक्यते। तद्वत् अत्रापि यदि सम्बुद्धि इति पदात् अङ्गम् इति आक्षिप्यते चेत्, अङ्गम् इति पदम् आक्षिप्यते चेत् अङ्गपदस्य अन्वयः कुत्र कर्तव्यः? सम्बुद्धि इत्यत्र अन्वयः कर्तव्यः। तथा च एवम् अन्वयः क्रियते चेत् तर्हि किं स्यात्? सूत्रार्थः एवं भवति। येङन्तात् ह्रस्वान्तात् अङ्गात् परा या सम्बुद्धिः हल् लुप्यते इति। सम्बुद्धिः हल् लुप्यते इति तत्र एवं सूत्रार्थः स्यात्। तथा च एवमेव सूत्रार्थं वदतु। किमर्थं? तत्र येङन्तात् ह्रस्वान्तात् अङ्गात् परः हल् लुप्यते सम्बुद्धेः अवयवः इति किमर्थं व्याख्यानं क्रियते इति प्रश्नः। अयं द्वितीयः प्रश्नः। तत्र प्रथमप्रश्नस्य एवं समाधानं भवति। तत्र यदि वयं सम्बुद्धेः प्रत्ययत्वात् तया सम्बुद्ध्या तत्प्रकृतेः अङ्गत्वम् आक्षिप्यते, ततः तस्य अङ्गस्य येङ्गा एवं ह्रस्वेन च विशेषितत्वात् येन विधिस्तदन्तस्य इति तदन्तविधिः अङ्गीकृत। तथा च येङन्तात् ह्रस्वान्तात् अङ्गात् परं हल् लुप्यते इत्यर्थलाभः भवति। एवं सति हे कतरत् इत्यत्र हल् न लुप्यते इत्यर्थः। हल् न लुप्यते। एवं सति अर्थात् उदाहरणार्थं हे कतरत् इत्यस्ति। हे कतरत् इति। हे कतरत् इत्यत्र तावत् किं भवति? हे कतरत् इत्यस्ति। हे कतरत् इत्यत्र एवं वर्तते। रूपादिकं तावत् एवं भवति। तत्र किं शब्दः वर्तते। किं शब्दस्य किं भवति? डचरच्चिति प्रत्ययः भवति। डचरच्चिति प्रत्ययः कश्चन। श्रूयते वा? किं भो? यद्यपि येङ् ह्रस्वात् सम्बुद्धेः इति सूत्रस्य आरम्भः सञ्जातः, इदं विधिसूत्रं वर्तते इत्युक्तवान्। येङ् ह्रस्वात् सम्बुद्धेः इति द्विपदात्मकं सूत्रं वर्तते। अत्र हल्न्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण हल् इत्यनुवर्तते। प्रथमान्तं वर्तते। कुतः इत्युक्ते लोपः इत्यत्र घञ् प्रत्ययः तावत् कर्मार्थे आगतः, अतः नो चेत् हलः लोपः इति हलः इति षष्ठी स्यात्। अत्र हल् इति प्रथमान्तं वर्तते इति कृत्वा लोपः इत्यत्र कर्मणि घञ् प्रत्ययः इति स्वीकर्तव्यः। तथा च अत्र अङ्गात् इति तावत् अर्थाल् लभ्यते। अर्थाल् लभ्यते इत्युक्ते आक्षिप्यते इत्यर्थः।
सम्बुद्धि इति प्रत्ययः तावत् तत्र आक्षिप्यते इत्युक्ते कथम् इत्युक्ते तत्र पूर्वमेव उक्तवान् अहं किमिति दिवा अभुञ्जानः देवदत्तः पीनो वर्तते इत्युक्ते तत्र रात्रिभोजनं तावत् आक्षिप्यते इति तद्वत् इति अत्र अनन्तरं किं वर्तते सम्बुद्धेः इत्यस्ति खलु अवयवषष्ठी वर्तते तथा च अवयवभूतः हल् इति एवञ्च सूत्रार्थः एवं भवति येङन्तात् तत्र अङ्गादित्यस्य येङ् ह्रस्वादिति विशेषणं तदन्तस्य संज्ञा स्यादिति येङन्तात् ह्रस्वान्तात् च अङ्गात् परं यत् सम्बुद्धेः अवयवभूतं हल् तत् लुप्यते इति फलितः सूत्रार्थः अत्र हे राम इति हे राम इत्यस्ति हे राम अत्र किं भवति हे राम सु इत्यवस्थायां हे राम सु इत्यवस्थायां सु इत्यत्र सकारोत्तर उकारः उपदेशाजननासिक इति सूत्रेण इत् भवति लोपश्च भवति तस्य लोप इति अनन्तरं राम स इत्यवस्थायां किं भवति राम इत्यत्र विद्यमान ह्रस्व अकारः वर्तते ह्रस्व अकारात् परे विद्यमानस्य सु इत्यस्य अर्थात् येङन्तात् ह्रस्वान्तात् अङ्गात् ह्रस्वान्त अङ्गो नाम राम इत्यत्र विद्यमान अकारान्तशब्दः ह्रस्वान्तः वर्तते तथा च ह्रस्वान्तः वर्तते इति कृत्वा तस्मात् परे हल् वर्तते स च कः वर्तते इत्युक्ते सोपि किं सम्बुद्धि अवयवभूतः हल् वर्तते कुतः तस्य सम्बुद्धि इति संज्ञा वर्तते तथा च तस्य लोपः भवति इत्युक्तत्वात् लोपे सति हे राम इति भवति रूपम् अत्र कश्चन प्रश्नः क्रियते भोः अत्र येङ् ह्रस्वात् सम्बुद्धेः इत्यत्र तावत् अङ्गात् इति आक्षिप्यते इत्युक्तवन्तः अङ्गादिति आक्षिप्तस्य अत्र ग्रहणं किमर्थं क्रियते इति प्रश्नः अर्थात् तन्मास्तु इति अङ्गादिति मास्तु इति एकः प्रश्नः अपरः प्रश्नः वर्तते खलु अङ्गादिति आक्षिप्यते परन्तु आक्षिप्त अङ्गादित्यस्य अन्वयः कुत्र भवति इत्युक्ते अङ्गात् परं अङ्गात् हल् लुप्यते इति हल् इत्यत्र अन्वयः वर्तते यद्यपि कुत्र अन्वयः भवति इदानीं देवदत्तः दिवा अभुञ्जानः पीनः वर्तते इत्युक्ते रात्रिभोजनं तावत् तत्र कल्प्यते रात्रिभोजनम् आक्षिप्यते तथा च देवदत्तस्य कुत्र अन्वयः भवति रात्रिभोजने एव अर्थात् रात्रिभोजनवान् देवदत्तः इति तथा च आक्षिप्ते एव अन्वयः यदा कदापि तत्र चैत्रे अन्वयः न भवति तद्वत् अत्रापि सम्बुद्धि आक्षिप्तस्य अङ्गादित्यस्य किं स्यात् सम्बुद्धि इत्यत्रैव अन्वयः स्यात् तत् कथं हल् इत्यत्र अन्वयः इति चेत् तत्र अयं द्वितीयः प्रश्नः वर्तते उत्तरं तावत् समाधानम् अनन्तरं पश्यामः प्रथमतः अत्र अङ्गादिति आक्षिप्तस्य अत्र किमर्थं पदस्वीकारः कृतः इति प्रश्नः यदि अङ्गादिति न दीयते तर्हि किं स्यात् येङः ह्रस्वस्य च सम्बुद्धेः हल् लुप्यते इति एवमेव सूत्रार्थः अङ्गादिति नास्ति तर्हि सम्बुद्धेः प्रत्ययत्वात् तया सम्बुद्ध्या तत्प्रकृतेः अङ्गत्वम् आक्षिप्यते इत्युक्तं परन्तु अत्र आक्षिप्तस्य पदस्य अनुवृत्तिः नास्ति ततः तस्य अङ्गस्य येङा एवं ह्रस्वेन च विशेषणमपि नास्ति अत्र तदन्तविधिरपि नास्ति इति कृत्वा तत्र अङ्गपदमेव नास्ति इदानीं किं भवति हे कतरत् इत्यत्र समस्या भवति इति
हे कतरत् इति। नपुंसकलिङ्गात् कतरशब्दात् संबोधने प्रथमायाः एकवचने सुप्रत्यये कृते कतर सु इति स्थिते तत्र अदड्डतरादिभ्यः पञ्चभ्यः इति सूत्रं वर्तते। अनेन सूत्रेण कतर सु इत्यवस्थायाम् अदड्डतरादिभ्यः पञ्चभ्यः इति सूत्रेण सु इत्यस्य अदड् इति आदेशः भवति। अदड् इत्यत्र अद् ड् इति अदड् इति आदेशः भवति। ततः किं भवति, सु इत्यस्य अदडादेशे सति कतर अदड् इति भवति। कतर अदड् इति अदड् इत्यवस्थायां तत्र डकारस्य इत्संज्ञा लोपश्च भवति। डकारस्य हलन्त्यम् इति सूत्रेण डकारस्य लोपः भवति। तथा च किं भवति इदानीम् अदड् इत्यत्र अद इत्यस्ति। अद इत्यवस्थायां तदा कतर अद इत्यस्ति। डित्वात् टेः लोपः भवति। डकारस्य इत्संज्ञायां सत्यां तत्र अद इत्यत्र दकारोत्तर अकारः अपि लुप्तः भवति। तथा च किं भवति, तस्य न कतर इत्यत्र विद्यमान रेपोत्तर अकारस्य लोपः भवति। तथा च रेपोत्तर अकारस्य लोपे सति किं भवति, कतर अद् इति भवति। कतर अद् इत्यवस्थायां तत्र कतर मिलित्वा कतरद् इति भवति। तत्र वावसाने इति सूत्रेण दकारस्य तकारः आगत्य कतरत् इति रूपं भवति। यद्यपि अत्र यदि येङ् ह्रस्वात् इत्यत्र येङः ह्रस्वस्य च अङ्गविशेषणत्वं न स्यात्, अर्थात् येङ् अन्तात् ह्रस्व अन्तात् अङ्गात् इति सूत्रार्थः यदि न स्यात् तर्हि कतरत् इत्यत्र तकारस्य ह्रस्वात् अकारात् परत्वात् एवं सम्बुद्धेः अवयवत्वाच्च। कुतः, सु इति प्रत्ययस्य खलु अदड् इति आदेशः आगतः। तथा च सुप्रत्ययावयवत्वात् अर्थात् अङ्गात् परे ह्रस्वात् परे विद्यमानत्वात् किं भवति, तस्य लोपः भवति। तर्हि हे कतर इति अनिष्टं रूपं संजायेत, हे कतरत् इति इष्टं रूपं न जायेत। परन्तु अस्माकम् इष्टं रूपं किं वर्तते, हे कतरत् इति रूपं वर्तते। हे कतरत् इति यदि अत्र तकारस्य लोपवारणाय अङ्गात् इति आक्षिप्तस्य पदस्य ग्रहणं कर्तव्यम् इत्यर्थः। अङ्गादिति पदस्य ग्रहणं कर्तव्यं। तथा च अङ्गस्य विशेषणत्वे तावत् इदानीं सूत्रार्थः किं भवति, इदानीं येङन्तात् ह्रस्वान्तात् अङ्गात् परे विद्यमान सम्बुद्धेः हल् लुप्यते इति, सम्बुद्धेः अवयवभूतः हल् इति। इदानीं पश्यतु, इदानीं कतर् इत्यस्ति। कतर् इति अर्थात् अत्र अकारः लुप्तः वर्तते डित्वात् कतर् इत्यस्ति। अदड् इत्यत्र अत् इत्यस्ति। इदानीं तकारः ह्रस्वात् परे वर्तते, परन्तु ह्रस्वात् परे विद्यमानत्वेपि तस्य अङ्गसंज्ञा नास्ति। अर्थात् अङ्गसंज्ञा तावत् कस्य वर्तते, कतर् इत्यस्य वर्तते, कतर् इत्यस्य। तथा च यस्य अङ्गसंज्ञा वर्तते सः न ह्रस्वान्तः वर्तते। यश्च ह्रस्वात् परे विद्यते तस्य अङ्गसंज्ञं नास्ति। अतः केवलं कतर् इत्यस्य अङ्गसंज्ञा वर्तते, न तु कतर इत्यस्य। कुतः, अत् इत्यत्र विद्यमान अकारः ह्रस्वः प्रत्यये अन्तर्भवति, न तु अङ्गे। तथा च तदर्थम् आक्षिप्तस्य अङ्गादिति ग्रहणे तावत् कतरत् इत्यत्र तकारस्य लोपः न भवति। तदर्थं किं कर्तव्यम्, अस्य
किम् आक्षिप्तस्य अङ्गादित्यस्य ग्रहणं कर्तव्यम् इति सूत्रार्थः भवति। अनन्तरम् अनन्तरं किं वर्तते, अपरः प्रश्नः कृतः आसीत्, कः भोः अङ्गादिति भवतु नाम तस्य किमर्थं हल् इत्यस्मिन् अन्वयः सम्बुद्धि इत्यस्मिन् अन्वयः खलु कर्तव्यः, तर्हि किं स्यात् सूत्रार्थः, एवं येङन्तात् ह्रस्वान्तात् अङ्गात् परा या सम्बुद्धिः हल् लुप्यते इति सूत्रार्थः स्यात्। सम्बुद्धिः हल् लुप्यते इति। एवं सति किं स्यात्, हे कुलम् इत्यस्ति, हे कुलम् इति, कुलं कुले कुलानि इति रूपं भवति। अत्र हे कुलम् इत्यस्ति, कुलम् इत्यत्र कुलशब्दः, कुलशब्दस्य सम्बोधने तावत् एकवचने सुप्रत्ययः भवति। सुप्रत्यये सति तस्य सुपः किं भवति, अम् प्रत्ययः आगच्छति। अम् इति आदेशः, अतोम् इति सूत्रेण अतोम् इति अम् आदेशः भवति, अर्थात् सुप्रत्ययः गच्छति, अम् इति तिष्ठति। तथा च अतःपरस्य सु इत्यस्य अम् आदेशः, तथा च कुला अम् इत्यभवत्। कुला अम् इत्यवस्थायाम् अत्र किं भवति, इदानीं कुला अम् इत्यवस्थायां अमिपूर्वः इति सूत्रेण पूर्वरूपम् आगत्य कुलम् इति रूपं सिद्ध्यति, परन्तु अत्र कुलम् इति रूपं न सिद्ध्येत्। कुतः, कस्मात् कारणात् इत्युक्ते, अत्र इदानीं भवदुक्तरीत्या यदि व्याख्यानं कुर्मः तर्हि किं स्यात्, येङन्तात् ह्रस्वान्तात् अङ्गात् परा या सम्बुद्धिः हल् लुप्यते इति। अर्थात् इदानीं कुलम् इत्यत्र तावत् कुलम् इत्यस्ति खलु, कुलम् इत्यत्र तावत् किं वर्तते, येङन्तात् ह्रस्वान्तात्, ह्रस्वान्तः वर्तते कुल इति, तस्मात् परे विद्यमाना या हल् नाम मकारः, तस्यापि लोपः स्यात्, तस्यापि लोपः स्यात्। तथा च तस्य लोपे सति कुलम् इति रूपं न सिद्ध्येत्, केवलं कुल इति रूपं सिद्ध्यति। अतः इष्टरूपसिद्ध्यर्थं किं कर्तव्यम् इत्युक्ते, अत्र किम् अस्मदुक्तरीत्या व्याख्यानं कर्तव्यम्। अर्थात् येङन्तात् ह्रस्वान्तात् येङन्तात् ह्रस्वान्तात् परे हल् लुप्यते सम्बुद्धेः अवयवः चेत् इति। येङन्तात् ह्रस्वान्तात् परे हल्, अर्थात् हल् वर्णः तावत् कुत्र भवितव्यः, येङन्तात् ह्रस्वान्तात् परे, अर्थात् ह्रस्वान्तात् परे अङ्गात् परे विद्यमान हल् लुप्यते सम्बुद्धेः अवयवः चेत्। परन्तु इदानीं तावत् किं वर्तते, तत्र ह्रस्वान्तात् अङ्गात् परे अकारः विद्यते, न तु मकारः। तथा च तत्र अस्मदुक्तरीत्या व्याख्यानं क्रियते चेत् मकारः परे नास्ति इति कृत्वा तस्य लोपः न भवति, अतः एवं व्याख्यानं कर्तव्यम् इत्यभिप्रायः। अनन्तरं वर्तते सूत्रे येङ्ग्रहणं किमर्थम् इति। यदि सूत्रे येङ्ग्रहणस्य फलं तावत् एवमुच्यते, हरिशब्दात् विष्णुशब्दाच्च सम्बुद्धौ सुप्रत्यये कृते हरि सु इत्यस्ति, विष्णु सु इत्यस्ति। ततः ह्रस्वस्य गुणः इत्यनेन इकार उकारयोः गुणः भवति, तदा हरे सु विष्णो सु इति भवति। येङ् ह्रस्वात् सम्बुद्धेः इत्यत्र यदि येङ् ग्रहणं न क्रियेत तर्हि अत्र ह्रस्वात् परत्व अभावात्, हरे सु इत्यत्र ह्रस्वात् परत्व अभावात् सम्बुद्धिलोपः न स्यात्। तथा च हे हरे हे विष्णु इति रूपाणि न सिद्धेयुः। अतः येङ्ग्रहणं कृतं वर्तते। अतः येङन्तात् परत्वात् हरे सु इत्यत्र येङन्तः वर्तते, विष्णो सु इत्यत्र येङन्तः वर्तते इति कृत्वा तस्य लोपः भवति। तथा च लोपे सति ननु अत्र एवमपि प्रश्नं कर्तुं शक्नुमः, किमित्युक्ते
ह्रस्वस्य गुणः इत्यनेन विधीयमानात् गुणात् पूर्वमेव अर्थात हे हरि सु हे विष्णु सु इत्यवस्थायाम् एव ह्रस्वात् परत्वात् विद्यमानत्वात् सु इति प्रत्ययः तस्य लोपः स्यात् येङ् ह्रस्वात् सम्बुद्धेः इति ह्रस्वात् परे विद्यते इति कृत्वा ततः गुणः भवतु इति शङ्कायां तत्र येङ् ह्रस्वात् सम्बुद्धेः इत्यनेन विधीयमानस्य लोपस्य अपेक्षया परत्वात् गुणः एव भवति परत्वात् गुणः एव यद्यपि हरि सु इत्यस्ति तत्र येङ् ह्रस्वात् सम्बुद्धेः इति लोपस्य प्रसक्तिः वर्तते एवं गुणस्य प्रसक्तिरपि वर्तते गुणस्य प्रसक्तिः ह्रस्वस्य गुणः इति तथा च उभयोः मध्ये कः भवति इत्युक्ते परत्वात् गुण एव भवति किञ्च सम्बुद्धिलोपे कृते अपि इदं सूत्रं न केवलं परसूत्रं वर्तते गुणविधायकं सूत्रं ह्रस्वस्य गुणः इति अपि तु नित्यसूत्रमपि विद्यते नित्यसूत्रं किमर्थम् इत्युक्ते नित्य इत्यस्य लक्षणं किं भवति कृताकृतप्रसङ्गी यो विधिः सः नित्यः इति अत्र सम्बुद्धिलोपे कृते अपि प्रत्ययलुप्ते अपि प्रत्ययाश्रितं कार्यं भवति अर्थकेन प्रत्ययलोपे प्रत्ययलक्षणम् इति सूत्रेण प्रत्ययलक्षणमाश्रित्य गुणो भवत्येव एवञ्च सम्बुद्धिलोपे कृते अकृते च गुणस्य प्रवृत्त्या गुणविधायकसूत्रं नित्यसूत्रं भवति तथा च नित्यसूत्रत्वात् प्रथमतः किं भवति तेनैव सूत्रेण गुणः भवति गुणः आगत्य हरे इति भवति तथा च इदानीं ह्रस्वान्तत्व अभावात् तत्र येङ् ह्रस्वात् इति सूत्रेण लोपः न स्यात् अतः येङ् ग्रहणं कर्तव्यं येङ् ग्रहणे कृते तावत् तत्र नास्ति समस्या एवं रूपाणि सिद्ध्यन्ते तथा च हे राम इति रूपं भवति एवमेव हे रामौ हे रामाः इति हे रामौ हे रामाः इत्यत्र कथं भवति इत्युक्ते हे राम प्लस् औ इत्यस्ति हे राम औ इत्यवस्थायां किं भवति राम औ तत्र विशेषः नास्ति वृद्धिः आगच्छति हे रामौ इति रूपं सिद्ध्यति एवं हे राम जस् इति तत्र राम जस् इत्यत्र राम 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 जस् इत्यस्ति राम अस् इति तत्र किं भवति पूर्वोक्तरीत्या प्रथमयोः पूर्वसवर्णः इति पूर्वसवर्णदीर्घः आगत्य रूपं सिद्ध्यति इत्यर्थः अत्र अयं विशेषः वर्तते सम्बोधनम् इत्युक्तं कारकविशेषः वर्तते सः अतः अस्य अस्मात् पूर्वं तावत् हे अयि है एतेषां शब्दानां प्रयोगाः तत्र तत्र भवन्ति यथा कुत्र किं भवति इत्युक्ते सर्वत्रापि हे इति ऐ इति है इति वा प्रयोगः भवति यदा तावत् कुत्सा भवति अर्थात् क्रोधः भवति तदा वाक्यस्य प्रयोगे सम्बोधनपूर्वं तावत् रे इति धिक् इति प्रयोगः भवति सोऽपि सम्बोधनद्योतकः कश्चन शब्दः रे मूर्खा इति वदन्ति धिक् मूर्खा इति वदन्ति यदा त्वरा भवति तदा रे हे शब्दयोः द्वित्वं भवति रे रे रावण दीयतां जनकजा इति हे हे यशोदे तव बालकोऽसौ इत्यादौ तत्र हे इति द्वित्वं भवति तदा क्वचित् अन्ते अपि है हे इति राम है इत्यादि प्रयोगाः अपि सन्ति लोके तावत् एवं तत्र कश्चन श्लोकः अपि स्मर्यते एवं है हे शब्दौ विनापि स्यात् क्वचिदन्ते तयोस्थितिः है हे शब्दौ विनापि अर्थात् हे राम इत्यत्र सर्वत्रापि हे इति वा है इति वा प्रयोगः अवश्यं भाव्यमिति नास्ति नियमः राम इत्यपि अस्ति तथा च है हे शब्दौ विनापि स्यात् क्वचिदन्ते तयोस्थितिः अन्ते तयोः अर्थात् राम हे इत्यपि वर्तते यथा राम प्रसीदत्वं राम प्रसीदत्वं तत्र हे शब्दः नास्ति है शब्दः नास्ति राम हे त्वां भजाम्यहम् इत्यस्ति राम हे इति प्रयोगः अपि वर्तते इति व्यवहारः श्रूयते अस्माकं
एतावद् अलम् इति मन्ये किं भो चिन्तनं वदतु रात्रौ भवतु